श्रीमद्भागवतं सम्पूर्णतया। श्रीमद्भागवते भागवतामुनि प्रथमस्कन्धे कथाकथनस्य अवसरं सज्जीकरोति। द्वितीयस्कन्धे प्रवेशे मनुष्यस्य उच्चतरपदवी अमृतत्वं प्रतिपाद्यते। ततः विदुरस्य प्रश्नः, तस्य प्रश्नस्य उत्तरं च आगतम्। तृतीयचतुर्थस्कन्धे विदुर प्रश्न उत्तरं। पञ्चमे स्कन्धे भूविस्तारं परमहंसस्य जीवनं च द्रष्टुं शक्नुमः। तत् परमहंसप्राप्तिमार्गः षष्ठे स्कन्धे प्रथमः। तस्मिन् स्थाने निवसन्तयो सुरयो कथा षष्ठस्य च सप्तमस्कन्धस्य च निरन्तरा अस्ति। अष्टमस्य नवमस्य मन्वन्तरविस्तारं। तेषु मन्वन्तरेषु निवसन्ता राजानः अवताराः च भवन्ति। एतावता स्कन्धेषु व्यक्तविचारानुसारेण आदर्शानुसारं जीवन्तं द्वारकाराजस्य कृष्णस्य कथा दशमस्कन्धे अस्ति। कृष्णः स्वविचारं दत्त्वा स्वस्य वैकुण्ठं प्रति प्रत्यागच्छति। एकादशस्कन्धे भागवतार्षि कथाकारणं परीक्षितमहाराजं महाधर्मं प्रमाणं कृत्वा ब्रह्मपदवीम् उन्नयति। जयम् अमृतपदवी मृत्योः अनन्तरं न प्राप्तव्या, अपि तु जीविते एव प्राप्तव्या इति वेदव्यासमुनि अनेकेषु कथासु बोधयति।